श्रीलक्ष्मी रमणं नौमि गौरी रमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद् विवर्तते। भूषणसारः लकारार्थनिर्णयः। अद्यतन तारिका तावत् 25th जून् मासस्य 2024 तृतीयकक्ष्या किल चतुर्थकक्ष्या। इदानीं लकारार्थनिर्णये व्याख्यां पश्यामः। तत्र वस्तुतस्तु दण्डमुहूर्ताद्यात्मकः खण्डकालः एव वर्तमानत्वानिना लडादिवाच्यः इति विद्यते। मूलग्रन्थे तावत् लट् प्रत्ययस्य अर्थः प्रारब्ध अपरिसमाप्तत्वम् अर्थः तदेव वर्तमानत्वं। प्रारब्ध अपरिसमाप्तत्वं कुत्र अस्ति इति पृष्टे क्रियायाम् अस्ति इति उक्तं। पठति इत्यादौ अधिश्रयणादि अधश्रयणान्ते मध्ये तदस्ति। अधिश्रयणं नाम व्यापारः, अधश्रयणं नाम व्यापारः। अधिश्रयणादि अधश्रयणान्ते मध्ये तदस्ति इत्युक्ते क्रियायामेव वर्तमानत्वं विद्यते। क्रियायां विद्यमानं वर्तमानत्वं किं रूपम् इति पृष्टे प्रारब्धापरिसमाप्तत्वं। तादृशप्रारब्धापरिसमाप्तत्वरूपवर्तमानत्ववाचकः लट् लकारः। एवञ्च लडादिवाच्यः स एव व्यापारः इति पङ्क्त्यनुरोधेन तथैव भवति। तदानीं पृष्टं ननु किमर्थं कालः तावत् पृथगेव किल वाच्यः। तत्र क्रियायां विद्यमानः कश्चन धर्मविशेषः इत्युक्ते प्रारब्धा क्रिया। प्रारब्धत्वं कुत्र विद्यते? क्रियायां विद्यते। अवगतं वा? एवञ्च क्रियानिष्ठः यः प्रारब्धत्वरूपः धर्मः स एव लड्वाच्यः इत्युक्ते कालः किल लड्वाच्यः इति वक्तव्यं। कालः एतस्मात् भिन्नः एव किल। लडादीनां लकाराणां कालः अर्थः इति निरुक्तभाष्ये विद्यते। अतः दण्डमुहूर्ताद्यात्मकः कालः एव दण्डमुहूर्तः इति कश्चन स्वीक्रियते अस्माभिः। स च दण्डमुहूर्तः काञ्चन क्रियाम् आदाय एव ग्राह्यः। इत्युक्ते एवमस्ति, तत्र काचन क्रिया भूतक्रिया वर्तमानक्रिया भविष्यत्क्रिया इति तादृशव्यवहारार्थं कालः अपेक्ष्यते। काले तावत् भूतत्वं वर्तमानत्वं भविष्यत्वम् इति तद्व्यवहारार्थं क्रिया अपेक्ष्यते किल। दण्डकालः स्वतन्त्रतया अयं वर्तमानकालः अयं भूतकालः इति वक्तुं न शक्नुमः। यां काञ्चन क्रियाम् आदाय एव वक्तुं शक्नुमः। इदानीं प्रश्नः एवं विद्यते, इतः पूर्वं लडादि वाच्यं किम् इति पृष्टे क्रियानिष्ठप्रारब्धापरिसमाप्तत्वम् इति उक्तं। तथा मास्तु, कालः विद्यते किल। कालपदार्थे यः दण्डमुहूर्तत्वं विद्यते, दण्डमुहूर्तः कालविशेषः, दण्डमुहूर्तत्वं काले स्यात्। एवञ्च काले यः यत् दण्डमुहूर्तत्वं विद्यते तादृशदण्डमुहूर्तत्वावच्छिन्नः दण्डमुहूर्तरूपः कालः स एव लड्वाच्यः भवतु। तथा अवगतं वा? ईषद्भेदः ரெண்டும் ஒருத்தர் அண்டிதான் இருக்காங்க. நீங்கள் சொன்ன போலக்க அவருடைய எங்கள் அப்பாவுக்கு ஏண்டா முக்கியத்துவம் கூட எனக்கு முக்கியத்துவம் கொடுன்ற மாதிரி. அதான் ரெண்டும் பரஸ்பரம் ஆசிரியம் இருந்தாலும் கூட ஹைலைட் எதை பண்ணுறது, அதுதான் சின்ன மைனூட் வித்தியாசம். तदर्थं किम् उक्तं गतकक्ष्यायां वस्तुतस्तु दण्डमुहूर्तादि आत्मकः, दण्डमुहूर्तात्मकः, होरात्मकः, एवं क्षणात्मकः, लवात्मकः, क्षणलवमुहूर्तकाष्ठय यामाहोरात्रपक्षमास इत्येवम् अस्तु। खण्डकालः एव वर्तमानत्वादिना लडादिवाच्यः वस्तुतः तदेव स एव वाच्यः। तद्गतं वर्तमानत्वं
तद्गतम् इत्युक्ते कालगतं। कालगतम् इत्युक्ते वर्तमानकालः इति कश्चन कालः उच्यते किल, तस्मिन् काले वर्तमानः कालः, तत्र किं विद्यते वर्तमानत्वं। तच्च तन्निष्ठवर्तमानत्वं किं रूपं, कालनिष्ठवर्तमानत्वम्। इतः पूर्वं तावत् क्रियानिष्ठवर्तमानत्वम् अधिकृत्य भाषितम्। इदानीं कालनिष्ठवर्तमानत्वं तत्तत् शब्दप्रयोगाधिकरणत्वमेव। तत्तत् शब्दः इत्युक्ते पचति इति अयं शब्दः। अस्य शब्दस्य यः कालः अधिकरणं विद्यते स एव तदेव अधिकरणत्वं किमित्युच्यते वर्तमानत्वम्। एवञ्च शब्दप्रयोगः इति पश्यतु। अपचत् इति वदामः, अपचत् इति नववादने वदामि, पचति इत्यपि नववादने एव वदामि, पक्ष्यति इत्यपि नववादने एव वदामि। अवगतं वा? एवञ्च तत्तत् शब्दप्रयोगाधिकरणत्वं विद्यते किल, तत् कुत्र स्यात्? अपचत् इत्यत्रापि अपचत् इति शब्दस्य प्रयोगाधिकरणत्वं कुत्र स्यात्? नववादने एव स्यात्। पचति इत्यत्रापि, अवगतं वा? एवञ्च चिन्तनीयः अंशः तत्र विद्यते। परन्तु पचति इति स्वीकृत्य वयं पश्यामः। पचति इत्यत्र पचति इति अयं शब्दः यस्मिन् क्षणे इति मास्तु, पचति इति शब्दस्य यः कालरूपः पदार्थः अधिकरणं विद्यते, तादृश अधिकरणत्वविशिष्टः स एव कालः किमित्युच्यते? वर्तमानः इत्युक्ते। अस्याः पङ्क्तेः अयमेव अर्थः। तद्गतं वर्तमानत्वं च तत्तत् शब्दप्रयोग अधिकरणत्वमेव। तदनन्तरम् अन्यः प्रश्नः, तर्हि नववादने यः खण्डकालः विद्यते स एव खण्डकालः इत्युक्ते एकक्षणाधिकनववादनम् इति स्वीकुर्मः। स एव कालः वर्तमानकालः स्यात्। परन्तु पचति इत्यत्र नववादनात् दशवादनपर्यन्तं पाकं कुर्वन् अस्ति। एवञ्च अनेकव्यापारविशिष्टक्रियायाः वर्तमानत्वं न स्यात्। तदर्थं किम् उक्तवान्? तदादिन्यायेन शब्दप्रयोगाधिकरणत्वेन अनुगमाच्च न शक्त्यानन्त्यम्। तर्हि शक्त्यानन्त्यम् इत्युक्ते पचति इति नववादने प्रयुङ्क्ते। एवञ्च पचति इति नववादने यः लट्लकारः प्रयुज्यते, तादृशलड्लकारवाच्यत्वं कुत्र विद्यते इत्युक्ते नववादनरूपे, साक्षात् नववादनरूपे एव काले स्यात्। तत्र एकनिमेषाधिकद्विनिमेषाधिककालेषु कालादिषु द्विनिमेषादिकालेषु तावत् वर्तमानत्वं न स्यात् इति प्रश्ने तदर्थं तदादिन्यायः इत्युक्ते तत्र तत्तत् शब्दप्रयोगाधिकरणत्वं यस्मिन् काले विद्यते तादृशकालम् आदित्वेन गृहीत्वा अनेकव्यापारविशिष्टा या क्रिया विद्यते सा अपि किमित्युच्यते? या क्रिया विद्यते, क्रिया मास्तु, तादृशक्रियाणाम् आधारभूतः यः कालः विद्यते, ये कालाः सन्ति इत्युक्ते तत्र 2:09 दशवादनपर्यन्तं ये खण्डकालाः सन्ति, तेऽपि कालाः कथं सन्ति इति पृष्टे एवं रीत्या सन्ति इत्युक्ते तदादिन्यायेन अनुगमः अस्ति, अस्माकम् अनुगमः अस्ति। सः आदिः इत्युक्ते एतेऽपि खण्डकालाः तादृश किं तथा एव इत्युक्ते शब्दप्रयोगाधिकरणीभूताः एव इत्येवम् अनुगमः अस्माकम् अस्ति। अनुगमस्य विद्यमानत्वात् तेऽपि खण्डकालाः वर्तमानकालाः एव। एवं तत्र समाधानं तावत्पर्यन्तं पाठितं। यद्येवमपि तत्तत्कालत्वेन तत्तत्कालबोधस्य अनुभवसिद्ध अनुपपत्तिः इति विभागः अन्यः वदति न तथापि इदानीं तावत् पश्यतु, तत्र अनेकव्यापारविशिष्टा काचन क्रिया, एका क्रिया इति अङ्गीक्रियते।
सः विषयः अन्यः तत् त्यज्यताम्। परन्तु इदानीम् इतः पूर्वं तावत् क्रियाविषये एव अस्माभिः भाषणं कृतम्। इदानीं कालविषये, काले एव वर्तमानत्वं विद्यते, कालविषये एव। काले तदादिन्यायः भवता इदानीम् उक्तं। काले क्रियायां तावत् तदादिन्यायं स्वीकर्तुम् उचितम्। इत्युक्ते लोकव्यवहारः अस्ति। कथं व्यवहारः? पाकक्रिया इत्युक्ते पाकक्रियायां यद्यपि अनेके अवान्तरव्यापाराः सन्ति, तथापि सर्वानपि अवान्तरव्यापारान् आदाय एकीकृत्य आरम्भव्यापारम् आरम्भभूत अवान्तरव्यापारं, तत्र अन्त अवान्तरव्यापारं, मध्ये विद्यमान अवान्तरव्यापारं, व्यापाराः इति एतत् सर्वं स्वीकृत्य वयं किं व्यवहरामः? एका क्रिया, पाकक्रिया। तत्तावत् लोकव्यवहारे अस्ति, अङ्गीकरोमि। परन्तु तादृश तदादिन्यायः त्वया कालविषयेपि विनियुज्यते। तदादिन्यायः तद् उचितं नास्ति इति भाति। किं कारणम् इत्युक्ते कालविषये अस्माकं प्रतीतिः एवमस्ति। एकक्षणाधिकनववादनम् अन्यत्, द्विक्षणाधिकनववादनम् अन्यत्, पञ्चनिमेषाधिकनववादनम् अन्यत्, एवं पृथक् पृथगेव प्रतीतिः विद्यते। क्रियाविषये तावत् नववादनादारभ्य दशवादनपर्यन्तं ये अवान्तरक्रियाः सन्ति, तान् सर्वान् व्यापाराः सन्ति, तान् सर्वानपि व्यापारान् एकीकृत्य एका क्रिया इति व्यवहारः तावत् अस्ति, अङ्गीकुर्मः। परन्तु कालविषये नववादनादारभ्य दशवादनपर्यन्तम् एक एव कालः इति तावत् व्यवहारः नास्ति किल, अवगतं वा? अतः तदादिन्यायस्य कालविषये सञ्चारः तावत् उचितः न भाति इति पृच्छति। यदि एवमपि इत्युक्ते एवं समाधाने उक्तेपि तत्तत्कालत्वेन तत्तत्कालबोधस्य अनुभवसिद्धत्वात् तत्तत्कालस्य इत्युक्ते 15 निमेषाधिकनववादनकालः कथम् अनुभवविषयः भवति इत्युक्ते 15 निमेषाधिकनववादनत्वेन एव सः बुध्यते। ननु नववादनादारभ्य दशवादनपर्यन्तम् एक एव कालः इति अनुभवः अस्ति वा? क्रियायाम् अस्ति, एका पाकक्रिया इति। இது ரொம்ப மைன்யூட்டான கேள்வி. इति सः पृच्छति। अनुभवसिद्धः यः सः तस्य अनुपपत्तिः तत्तत्कालत्वेन तत्तत्कालबोधस्य अनुभवसिद्धानुपपत्तिः इति विभाव्यते इति यदि एवं विभावना अस्ति तव तदा अस्तु शब्दप्रयोगाधिकरणवृत्ति कालत्वव्याप्यधर्मत्वेन उपलक्षित तत्तत्कालावच्छिन्नः तत्तत्कालत्वावच्छिन्ने एव लटः शक्तिः एवमस्तु। किं वदति? तदा अस्तु शब्दप्रयोगाधिकरणवृत्ति, शब्दप्रयोगः कदा कस्मिंश्चित् काले, कस्मिंश्चित् काले। एवञ्च शब्दप्रयोगस्य अधिकरणं किं विद्यते इत्युक्ते नववादनकालः। तस्मिन् नववादनरूपे काले किं विद्यते? कालत्वं विद्यते। पश्यतु, शब्दप्रयोगाधिकरणवृत्ति, प्रयोगाधिकरणं तावत् नववादनरूपः कालः, तद्वृत्ति किं विद्यते? कालत्वं। तादृशकालत्वव्याप्यधर्मत्वेन उपलक्षित तत्तत्कालावच्छिन्नः कालः, उपलक्षित कालत्वावच्छिन्नः कालः इत्युक्ते साक्षात् नववादनरूपः यः कालः तस्मिन्नेव काले तादृशकालत्वं विद्यते। किं कालत्वं विद्यते? शब्दप्रयोगाधिकरणवृत्तिकालत्वं विद्यते। तादृशकालत्वव्याप्य इत्युक्ते अयं कालः, नववादने यः कालः सः कालः तावत् व्यापकः। अन्ये कालाः इत्युक्ते तत्र एकनिमेषाधिकनववादनादारभ्य दशवादनपर्यन्तं ये कालाः ते कालाः व्याप्याः। व्यापकः कः?
नववादने यः कालम् अहं वदामि अत्र कालत्वम् इति विद्यते एवमेव अहं तावत् व्यवहारसौकर्यार्थं कालः इति वदामि तत्र तावत् कालत्वम् इत्येव शब्दप्रयोगाधिकरणवृत्तिकालत्व शब्दप्रयोगाधिकरणम् इति व्यक्तिः ग्राह्या प्रयोगाधिकरणवृत्तिकालत्वम् इति तावत् धर्मः ग्राह्यः प्रयोगाधिकरणवृत्तिकालत्वव्याप्य तादृशकालत्वव्याप्य धर्मत्वेन व्याप्य धर्मत्वं कुत्र विद्यते इत्युक्ते इतर इत्युक्ते द्व्यधिकनववादनादारभ्य तादृशकालेषु धर्मत्वेन उपलक्षित धर्मत्वेन अस्माभिः अङ्गीक्रियते उपलक्षित तत्तत् कालत्वावच्छिन्ने उपलक्षित एकम् उदाहरणत्वेन स्वीकुर्मः इदानीं 2 निमेषाधिकनववादनम् अस्ति वस्तुतः 1 निमेषाधिकनववादनरूपः कालः एव पचति इति शब्दप्रयोगस्य अधिकरणम् एवञ्च पचति इति अधिकरणं यः कालः 1 निमेषाधिकनववादनं तद्वृत्तिकालत्वं तत्र एव कालत्वं विद्यते तादृशकालत्वव्याप्य धर्मः कुत्र अस्ति इत्युक्ते 2 निमेषाधिकनववादनादारभ्य दशवादनपर्यन्तं तादृशव्याप्य धर्मत्वेन उपलक्षिताः सन्ति ते कालाः इत्युक्ते 2 निमेषाधिकनववादनादारभ्य दशवादनपर्यन्तं विद्यमानखण्डकालाः एतादृशकालत्वव्याप्य धर्मत्वेन उपलक्षित तत्तत्कालत्वावच्छिन्न उपलक्षितानि यानि तत्तत्कालत्वानि इत्युक्ते 2 निमेषाधिकनववादने एकं कालत्वं विद्यते 3 निमेषाधिकदशवादने नववादने एकं कालत्वं विद्यते एतादृश तत्तत्कालत्वावच्छिन्नाः के पदार्थाः इत्युक्ते सर्वेपि इत्युक्ते खण्डशः इति अस्माभिः वक्तव्यं प्रायः 60 निमेषाः भवेयुः अथवा 69 निमेषाः भवेयुः अवगतं वा एवञ्च एते सर्वेपि ग्राह्याः एवञ्च लटः कुत्र लट् लकारस्य कुत्र शक्तिः इत्युक्ते एतेषु सर्वेषु अपि शक्तिः एतेषु अवगतं वा परन्तु अत्र कः प्रश्नः इत्युक्ते इदानीं घट्टकुटीप्रभातायितम् इति विद्यते जानीमः वयं तत्र घट्टः इत्युक्ते ट्याक्स् इति टोल् इति वदामः तदर्थं काचन कुटी विद्यते इदानीं तावत् वयं टोल् गेट् इति वदामः तद्वत् एकं स्वल्पगृहं स्यात् तदेव कुटी इति किं दर्भ वल्कलनिरूपितं तृणादि शुल्कः तृणादिपर्णनिर्मितं गृहं घट्टः इति अनेन मार्गेण यदि गच्छामः तर्हि घट्टं दद्याम् इति कृत्वा अन्येन मार्गेण गच्छति रात्रौ तावत् अटनं कृत्वा प्रभातसमये पुनः यदि पश्यति तर्हि तदेव स्थानम् आपतितम् एवञ्च बहुदूरं पर्यटनं कृतं तावदेव कार्यं न साधितम् एतादृशस्य तावत् घट्टकुटीप्रभातः इत्येवं प्रभातायितम् इत्युक्ते प्रभातः इव प्रभाते यः व्यवहारः तत्सदृशः व्यवहारः इत्यर्थः घट्टकुटीप्रभातः इव एतज्जातम् इत्यर्थः इदानीं किं जातं प्रश्नः कः कृतः इत्युक्ते तत्तत् शब्दप्रयोगाधिकरणत्वमेव वर्तमानत्वम् इति यदि उच्यते तर्हि प्रथमकाले एव शक्तिः स्यात् यदि केनापि प्रकारेण सर्वेषु अपि कालरूपव्यक्तिषु व्यक्तिः इत्युक्ते अनन्ताः भवेयुः कालरूपव्यक्तिषु यदि शक्तिः तर्हि नानाशक्तिः इति इदानीं नानाशक्तिः इत्येव किल आपतितम् इदानीं वचनं कथं विद्यते पश्यतु
यदि तत्तत् कालत्वेन तदा अस्तु शब्दप्रयोगाधिकरणवृत्तिकालत्वव्याप्यधर्मत्वेन उपलक्षित तत्तत् कालावच्छिन्न इत्युक्ते तत्तत् कालावच्छिन्नपदार्थाः अनेके सन्ति किल, अनेकव्यक्तयः सन्ति किल, तर्हि पृथक् पृथक् शक्तिः इति स्यात्। एवञ्च किञ्च परिष्कारः कृतः एव, मया पाठनकाले तथा न उक्तम् इति अहं वदामि। पश्यतु, 2 निमेषाधिकनववादनं तावत् पृथक् व्यक्तित्वेन न स्वीक्रियते। 3 निमेषाधिकनववादनम् इत्युक्ते 3 निमेषाधिकनववादनत्वावच्छिन्नः कालः, 3 निमेषाधिकनववादनकालः, घटत्वावच्छिन्नः पदार्थः घटः इति तत्र पृथक् पृथक् गृह्यते। तथा 2 निमेषाधिकनववादनकालः पृथक्, 3 निमेषाधिकनववादनकालः तथा न गृह्यते। अस्माभिः एतादृश पश्यतु, 2 निमेषाधिकनववादनकालः वा भवतु, 3 निमेषाधिकनववादनकालः भवतु, अथवा एकोनषष् तदेव किल, एकोनषष्ट्यधिकनववादनः वा नववादनकालः वा भवतु, सर्वोऽपि कालः तादृशत्वेन तत्र 2 निमेषाधिकदशवादनत्वेन रूपेण तेषां ग्रहणं न, अपि तु एवं रूपेण, केन रूपेण इत्युक्ते तत्तत् शब्दप्रयोगाधिकरणवृत्तिकालत्वव्याप्यधर्मत्वेन एतादृश तत्तत् शब्दप्रयोगवृत्तिकालत्वव्याप्य एतादृशकालत्वव्याप्यधर्माः केषु सन्ति इत्युक्ते एतेषु सर्वेषु अपि 59 कालेषु, उदाहरणार्थं वदामि, 59 निमेषरूपकालेषु एतत् सर्वमस्ति। किम् अस्ति? तत्तत् शब्दप्रयोग अधिकरणवृत्तिकालत्व व्याप्य धर्मत्वेन उपलक्षिताः पदार्थाः. அப்படிதா அந்த காலத்துவத்தினால व्याप्यत्वेन उपलक्षितமான पदार्थங்கள். एवं च इदानीं तावत् एका एव शक्तिः, तत्र अयं वादः पूर्वमेव आगतः। इदानीं तावत् यदि व्यक्तौ शक्तिः स्वीक्रियते, अनन्तशक्ति, तदानीं किम् उक्तं? तदेव स एव न्यायः अत्र, तदेकवारं पश्यन्तु। एवञ्च आरम्भकाले तावत् मया सम्यक् न उक्तं, ततः परिष्कारः कृतः। अवगतं वा? शब्दप्रयोगाधिकरणवृत्तिकालत्वव्याप्यधर्मत्वेन पश्यतु। अनन्तरं प्रश्नः भवति तत्र, पश्यतु, तत्र पदार्थत्वव्याप्य धर्मवत्वं कुत्र विद्यते इत्युक्ते द्रव्यादिषु विद्यते इति वयं वदामः। द्रव्य किमस्ति तत्? तदेव द्रव्यगुणकर्मसामान्यविशेषसमवायाभावः सप्तपदार्थाः इत्युक्ते तत्र पदार्थत्वव्याप्यत्वं कुत्र विद्यते? इतरेषु विद्यते किल? तत् साधु, परन्तु नववादने एव पचति इति शब्दः प्रयुक्तः। तर्हि नववादनरूपः कालः एव किं भवति? तत्तत् शब्दप्रयोगाधिकरणवृत्तिकालत्वावच्छिन्नः नववादनरूपः एव कालः भवति। 2 निमेषाधिक एते सर्वेपि एतादृशकालत्वव्याप्य धर्मत्वावच्छिन्नाः न भवेयुः किल? धर्मवत्वेन एतेषां ग्रहणं न भवति किल? किं कारणं? तादृशधर्मवन्तः न सन्ति एते। अवगतं वा? तदर्थं वदति, तदर्थमेव उपलक्षित इति वदामि। वस्तुतः स्वप्रतिपादकत्वे सति स्वेतरप्रतिपादकत्वम्। एवञ्च स्वप्रतिपादकत्वं किम्? एतत् शब्दप्रयोगाधिकरणवृत्तिकालत्वं कुत्र विद्यते इत्युक्ते नववादनरूपे काले एव, अथवा 1 निमेषाधिकनववादने, अथवा नववादनादपि 1 निमेषपर्यन्तं यः कालः विद्यते तत्र। द्व्यादिषु तावत् नैव भवति, परन्तु तथा उपलक्षणया तेषां
उपलक्षणया किम् उपलक्षणेन उपलक्षणमेव किल उपलक्षणेन तेषां ग्रहणं भवति अतएव उपलक्षित इति पदं प्रयुक्तम् अवगतं वा अथवा वस्तुतः तेषां तादृशव्याप्य धर्मवत्वं न भवति तदेव किल किं वदामः न्याये व्याप्य धर्मवत्वं न சொல்கிறீங்க நியாயம் தான் படிக்கிறீங்க என்ன தீபிகா பரியந்தம் படிச்சிருக்கேன் என்னது சரி अवगतं वा शब्दप्रयोगाधिकरणवृत्ति कालत्वव्याप्य धर्मवत्वेनोपलक्षित तत्तत्कालत्वावच्छिन्ने एव शक्यते अत एव तत्तत्कालत्वावच्छिन्नेषु इति बहुवचनं न प्रयुक्तम् एवञ्च तत्तत्काल என்னன்னா लट्लकारः पञ्चनिमेषाधिकनववादनं वर्तमानत्वेन बोधयति परन्तु पञ्चनिमेषाधिकनववादनत्वेन तस्य ग्रहणं न அப்படி சப்த பிரயோகம் உன்னை ஏன்டா கூப்பிட்டேன்னா உன்னை இதுக்காக கூப்பிடல காலேஜில் 10:11 கூப்பிட்டேன்னு அர்த்தம் என்ன அவர் கூப்பிட்டார் நான் ரொம்ப வேறு எங்கள் காலேஜில் இருக்கவே கூப்பிட்டார் ஒன்று ஸ்பெஷலாக ஒன்றும் கூப்பிடல என்னடா அதனால் கிளாஸில் இருக்கவே தான் கூப்பிட்டோமே தவிர தனியாக நம்ம என்ன இருக்குது நமக்கு என்னடா சொல்கிறேன் அஜா இப்போ புரிஞ்சுதா அதான் ஒன்று விஷயம் तत्र अवच्छिन्ने इति एकवचनं द्रष्टव्यम् उपलक्षित इति द्रष्टव्यं व्याप्यधर्मत्वेन उपलक्षिताः के पदार्थाः इत्युक्ते इतरे 59 पदार्थाः कालपदार्थाः कालव्यक्तयः पदार्थशब्दं तप्पु इल्ल अदु कालं पदार्थत्तु உள்ளதாண்டா வருது நமக்கு சின்ன வயசில் பதார்த்தம்னா இது மாதிரி உருண்டையாக இருக்கணும் போல இருக்குன்னு மனசில் பதிஞ்சிட்டு இல்லைடா அது எல்லாமே பதார்த்தம் தான் பதஸ்யார்த்தாக பதார்த்தாக அவ்வளோதானே क्रियारंभात् पूर्वं समाप्त्युत्तरं च अधीते पचति इत्यादि प्रयोगापत्तिस्तु स्ववृत्ति प्रागभावा प्रतियोगी वृत्तित्व स्ववृत्ति ध्वंसा प्रतियोगी प्रकृत क्रियानुयोगित्वाभ्यां विशेषितेन आधेयता संबंधेन इदानीम् इतः पूर्वं यः वादः कृतः त्वया यः वादः कृतः तस्य समाधानम् उच्यते शब्द इदानीं प्रारब्ध अपरिसमाप्तत्वं तावत् बहोः कालात् प्राग् या क्रिया आरब्धा तत्रापि प्रारब्धत्वं विद्यते अपरिसमाप्तत्वमपि विद्यते किल अत एव तस्य परिष्कारार्थमेव किम् आरब्धवान् तत्र कालविषये लक्षणम् आरब्धम् अवगतं वा क्रियाविषये यदि लक्षणम् आरभ्यते तर्हि श्रमः इति कालविषये कालविषयेपि पर्वताः सन्ति आत्मा अस्ति इत्यत्र सत्तारूपा क्रिया तावत् बहु कालात् पूर्वम् आरब्धा किल इत्युक्ते तदानीमेव प्रयोगरूपः विषयः स्वीकृतः अवगतं वा इत्युक्ते शब्दप्रयोग अधिकरणकालः इत्युक्ते तदानीं बहु कालात् पूर्वं या सत्ता आरब्धा या सत्ता क्रिया विद्यते अथवा सत्तायाः यः कालः विद्यते सः कालः न ग्रहीतुं शक्यः यद्यपि 10 वर्षपर्यन्तं सत्ता अस्ति तथापि अस्ति इति शब्दप्रयोगकाले यः शब्दप्रयोगस्य प्रयोगकाले यः कालः न சரியா வரல பாரு शब्दप्रयोगस्य अधिकरणं यः कालः न கரெக்டாக இருக்கும் புரிஞ்சுதா வேண்டாப்பா இவெல்லாம் இந்த மாதிரி போட ஆரம்பிச்சானா நமக்கு நம்ம பிரயோகத்தில் சிலெல்லாம் விட்டுரும் நீ சப்தத்தை பிரயோகம் பண்ணுற காலத்தில் எந்த நேரம் இருக்குன்னா காலம்னாலும் நேரம் ஒன்று தானடா அது ஒரு ஃப்ளோவில் ஓடிடும் கிடுகிடுன்னு கொஞ்சம் யோசித்து பார்த்தா சரியா இல்லைன்னு வரும்னா அதில் தான் அதிகரணம்னு சொல்லிட்டோம்னா சரியாயிடும் இது வேறு விஷயம் அப்போனா என்ன அர்த்தம்னா என்ன அதீதே பச்சதி இத்தியாதி பிரயோகாபத்திஸ்து அது வந்துடும் முடிஞ்சிருத்து காலம் அந்த முடிஞ்ச காலத்தில் கூட நாம் என்ன பண்ணலாம் பச்சதின்னு சொல்லலாம் இல்லையா இது மாதிரிலாம் வந்துடுமே என்ன அதுக்கு பதில் சொல்ல ஸ்வஹா